ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಮಾಘ ಮಾಸದ ಕೊನೆಯ ದಿನ ಮತ್ತು ಇವತ್ತು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಶುಭ ನಕ್ಷತ್ರವಾದ ಶ್ರವಣ ನಕ್ಷತ್ರ ಬಂದಿದೆ. ಈ ದಿನವು ಸೋಮವಾರದ ದಿನ ಬಂದಿದೆ ಮತ್ತು ಸೋಮವಾರದ ದಿನ ಶ್ರೀ ಶಿವದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು ಮತ್ತು ಮಾಘ ಮಾಸದಲ್ಲಿ ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರನ್ನು ಆರಾಧಿಸಬೇಕು. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಶಂಕರನಾರಾಯಣ ದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಮನೆಯಲ್ಲಿರುವ ಸರ್ವ ಬಾಧೆಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ, ಸುಖ, ಶಾಂತಿ ಮತ್ತು ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ತುಂಬಾ ಸಮಯದಿಂದ ಇದ್ದ ಕಷ್ಟ ಮತ್ತು ತಾಪತ್ರಯಗಳು ದೂರವಾಗ್ತವೆ, ಶಾರೀರಿಕ ರೋಗಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಮತ್ತು ತಾಳ್ಮೆ ಹೆಚ್ಚಾಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಮಹಾಶಿವರಾತ್ರಿ ಯಾವ ಮಾಸದಲ್ಲಿ ಬರುತ್ತದೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ, ಮಾಘ ಮಾಸದಲ್ಲಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಪುಷ್ಪಲತಾ. ಪುಷ್ಪಲತಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಮಾಘ ಮಾಸದ ನಂತರ ಬರುವ ಮಾಸ ಯಾವುದು? ಎ, ಚೈತ್ರ ಮಾಸ, ಬಿ, ವೈಶಾಖ ಮಾಸ, ಸಿ, ಆಷಾಢ ಮಾಸ, ಡಿ, ಫಾಲ್ಗುಣ ಮಾಸ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶಂಕರನಾರಾಯಣ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶಂಕರನಾರಾಯಣಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा। कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा। कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्। सुरेश्वरं वा परमेश्वरं वा वैकुण्ठलोकस्थितमच्युतं वा कैलासशैलस्थितमीश्वरं वा विष्णुं च शम्भुं च नमामि नित्यम्।